नमो नमः। अहमस्मि प्रकाशरञ्जन मिश्रः। गत कक्षायां वयं निरुक्तस्य निरुक्तकारस्य च परिचयविषये पठितवन्तः। अद्य निघण्टु शब्द निर्वचन विषये पठामः। तत्र निघण्टु शब्द वर्तते। निघण्टु इति नामक ग्रन्थः वर्तते। तस्य रचयिता आचार्य प्रजापति कश्यपः वर्तते। तद् पूर्वमेव चर्चा कृतम्। अद्य तत्र प्रारम्भे एव निरुक्ते आचार्यास्कः समाम्नायः समाम्नातः सव्याख्यातव्यः इति प्रारम्भे एव आचार्यास्कः स्वकीय निरुक्त ग्रन्थे कथयति। समाम्नायः, अत्र समाम्नायः एकं पदं, समाम्नातः अपरं पदं, सव्याख्यातव्यः अपरः पदः। तर्हि समाम्नायः इति किम् इति जिज्ञासायाम् अत्र उच्यते। गवादि देवपत्न्यन्तः शब्दसमुदायः समाम्नायः। गवादि देवपत्न्यन्तः इत्युक्ते गवादि शब्दात् आरभ्य देवपत्नी पर्यन्त ये शब्दाः सन्ति, शब्दसमुदायाः सन्ति, ते समाम्नायः इति उच्यन्ते। एवञ्च समभ्यस्यते इति समाम्नायः इति विग्रहे सम आंग पूर्वक अभ्यासार्थक ना धातुः अण प्रत्यये कृते सति युगागमः कृत्वा समाम्नायः इति शब्दस्य निष्पत्तिर्भवति। तत्र समाम्नाय इति शब्दे सम उपसर्ग वर्तते, सम आंग उपसर्ग द्वयं वर्तते। अत्र ना धातोः अण प्रत्ययं भवति, युग आगमः भवति। तत्र समाम्नायः शब्दस्य निष्पत्तिर्जायते। अर्थात गो शब्दात् आरभ्य देवपत्नी शब्दपर्यन्तं वैदिक शब्द समुदायः समाम्नायः इति उच्यते। अत्र वैदिक शब्द समुदायः इति वैदिक शब्दकोशः इति उच्यते। तत्र वैदिक शब्द समुदायो नाम वैदिक शब्दकोशः इत्यपि ज्ञायते। तत्र निघण्टु ग्रन्थः वर्तते, सः वैदिक शब्दकोशः इति नाम्ना अपि व्यवह्रियते। अग्रे चलामः। तर्हि समाम्नातः इति पदं वर्तते, तस्मिन् विषये चर्चयामः। समाम्नातः इत्युक्ते मंत्रार्थ परिज्ञानाय ऋषिभिः ग्रथीकृताः इति समाम्नातः। समाम्नातः ग्रथीकृताः इत्युक्ते एकत्रीकृताः इति भावः। सव्याख्यातव्यः इति सः यो समाम्नातः छन्दस्येवावतिस्थौ गवादि अन्यैर्वा निरुक्तैः यः समाम्नातः स एव उभय लक्षणोऽपि व्याख्यातव्यः। अत्र विभज्य इमानि अत्र नामानि, इमानि आख्यानानि, इमे उपसर्गाः, इमे निपाताः इति एवं रीत्या निर्वर्तव्यम् इत्यर्थः। इत्युक्ते सव्याख्यातव्यः इत्युक्ते इमानि नामानि, इमानि आख्यानानि, इमे उपसर्गाः, इमे निपाताः इत्यादयः ये भवन्ति, सः सव्याख्यातव्यः इति
उच्यते। व्याख्यातव्यः इत्युक्ते व्याख्यानम् इति। अग्रे चलामः तर्हि। अग्रे कथयति यास्कः, तमिमं समाम्नायं निघण्टव इत्याचक्षते। तम इमं समाम्नायं निघण्टव इति आचक्षते। तत्र तम इत्युक्ते पूर्वोक्त रूपम् इति। तम इति शब्दस्य कोऽर्थः, तर्हि पूर्वोक्त रूपं। समाम्नायः इत्युक्ते समाम्नाय पद प्रतिपाद्यम् इत्युक्ते समाम्नायः इत्युक्ते पूर्वमेव गवादिदेवपत्नी जो यह शब्द समुदायः वर्तते सः समाम्नायः। इमम् इत्युक्ते निरुच्यमाणलक्षणं निघण्टवः, निघण्टु पद प्रतिपाद्यम् आचक्षते कथयन्ति इत्युक्ते तम इमं समाम्नायम् इत्युक्ते यह शब्द समुदायः वर्तते सः निघण्टु नाम्ना ज्ञायते। अग्रे अत्र निघण्टु समाख्याधिकरणम् इति एकं प्रकरणम् अस्ति। तत्र प्रश्नः जायते, निघण्टवः कस्मात्? पूर्वमुक्तं तमिमं समाम्नायं निघण्टव इत्याचक्षते। तर्हि तम इमम् इत्यादि सर्वं ज्ञातं। तत्र निघण्टवः इति तर्हि प्रश्नः जायते, निघण्टवः कस्मात्? तर्हि उच्यते निगमा इमे भवन्ति। अत्र निगमा इमे भवन्ति इत्युक्ते निश्चयेन गमा निगमा इति। तत्र नि इति शब्दस्य कोऽर्थः इति जिज्ञासायां, निश्चयेन अधिकं वा निगूढार्था वा एते परिज्ञाताः सन्तो मंत्रार्थान् ज्ञापयन्ति बोधयन्ति इति निघण्टवः। निश्चयेन अधिकं वा निगूढार्थम् एते परिज्ञाताः मंत्रार्थान् ज्ञापयन्ति बोधयन्ति इति निघण्टवः। तत्र निगमा इति शब्दस्य कोऽर्थः, निगमा संज्ञकाः सन्तो निघण्टव एव इमे गवादयो भवन्ति इति। निगमा इत्युक्ते गवादयः ये भवन्ति ते निगमाः। तत्र आगम निगम इत्यादि वेदस्य पर्यायः अपि वर्तते। तत्र अग्रे कथयति, छन्दोभ्यः समाहृत्य समाम्नाताः। अत्र छन्दोभ्यः इत्युक्ते छन्दोभ्यः मन्त्रेभ्यः समाहृत्य, समाहृत्य इत्युक्ते एकत्रीकृत्य समाम्नाताः उक्ताः ग्रथीकृताः इति। तत्र पूर्वमेव समाम्नातः इति शब्दस्य शब्दविषये चिन्तितवन्तः। तर्हि छन्दोभ्यः समाहृत्य समाम्नातः इत्युक्ते छन्दोभ्यः मन्त्रेभ्यः समाहृत्य इत्युक्ते समाहृत्य इत्युक्ते छन्दोभ्यः इत्युक्ते मन्त्रेभ्यः, समाहृत्य इत्युक्ते एकत्रीकृत्य समाम्नाताः उक्ताः ग्रथीकृताः इति भावः। तर्हि कथयति, ते निगन्तव एव सन्तो निगमनान् निघण्टव उच्यन्त इत्यौपमन्यवः। अत्र निश्चयेन वा अधिकं वा निगूढार्थं वा एते परिज्ञाताः सन्तो मंत्रार्थान् ज्ञापयन्ति बोधयन्ति इति निघण्टवः इति विग्रहे। अत्र नि उपसर्गपूर्वक गम धातोः त्रिं प्रत्यय कृते सति अनुबंध लोपे गकारस्य स्थाने घकारः एवंच तकारस्य स्थाने टकारः नकारस्य स्थाने अनुस्वारः यदा परसवर्णः भवति तदा निघण्टु शब्दस्य निष्पत्तिर् भवति। ज्ञातं? यदा निघण्टु शब्द वर्तते
तर्हि निगन्तु इति शब्दः वर्तते। निगन्तु निघण्टु इत्युक्ते गकारस्य स्थाने घकारः, तकारस्य स्थाने टकारः, नकारस्य स्थाने अनुस्वारः, परसवर्णः यदा भवति तदा निघण्टु शब्दस्य निष्पत्तिः जायते इति आचार्य औपमन्यवः, एकः आचार्यः वर्तते औपमन्यवः, तस्य मतमस्ति। तत्र औपमन्यवः इति औपमन्यवः इति शब्दस्य व्युत्पत्तिर्भवति। तर्हि पश्यामः औपमन्यवः नाम औपमन्यवः इति शब्दस्य व्युत्पत्तिः उपरतं मन्युः क्रोधः यस्मात् उपमन्युः। तत्र मन्युक्रोधो नाम अस्ति। तत्र मन्युक्रोधः उपरतं मन्युः क्रोधः यस्मात् सः उपमन्युः। तस्य इत्युक्ते उपमन्योः अपत्यम् औपमन्यवः, उपमन्योः अपत्यम् औपमन्यवः। यथा दशरथस्य अपत्यं पुमान् दाशरथिः, तथैव अत्र उपमन्योः अपत्यं पुमान् अपि भवितुमर्हति। उपमन्योः अपत्यम् औपमन्यवः इति। तत्र निघण्टु यत् शब्दः वर्तते तत्र मूलशब्दः वर्तते निगन्तु। अत्र पश्यतु नकारस्य नि इति स्थाने नि एव भवति। तत्र मया उक्तं गकारस्य स्थाने घकारः, तर्हि गकारस्य स्थाने घकारः, तर्हि तकारस्य स्थाने टकारः। एतत् सर्वं कृत्वा निघण्टुः इति शब्दस्य निष्पत्तिर्जायते। अग्रे चलामः। तर्हि त्रिविधाः हि शब्दाः भवन्ति। शब्दाः कति विधाः भवन्ति? त्रिविधाः भवन्ति। तर्हि त्रिविधेषु शब्देषु उक्तक्रियाः प्रत्यक्षवृत्तिः भवति। उक्तक्रियाः ये शब्दाः भवन्ति ते प्रत्यक्षवृत्तयः। किमस्ति उक्तक्रियायां? तत्र निगमयित्री इति शब्दः वर्तते। इत्यत्र नि उपसर्गपूर्वक गम धातोः त्रिच् प्रत्यये निगमयित्री इति शब्दस्य निष्पत्तिर्भवति। तत्र उक्तक्रियाः वर्तते। यत्र क्रिया उक्ताः सन्ति, कथिताः सन्ति, सः प्रत्यक्षवृत्तयः इति। अन्तर्लीनक्रियाः परोक्षवृत्ताः वृत्तयः इत्युक्ते अन्तर्लीनक्रियाः ये सन्ति। अन्तर्लीन इत्युक्ते यः उक्ताः न सन्ति, अन्तर्लीनाः सन्ति। अन्तर्लीनाः लीनक्रियाः परोक्षवृत्तयः। तत्र परोक्षवृत्तिः यदा भवति तर्हि कीदृशं निघन्तु शब्दः भवति? तत्र निघन्तु इत्यत्र नि उपसर्गपूर्वक गम धातोः त्रिच् प्रत्ययम् अत्रापि भवति इति निघन्तु इति शब्दस्य निष्पत्तिः जायते। अग्रे चलामः। तर्हि अविज्ञातक्रिया अतिपरोक्षवृत्तयः। यत्र क्रियाः अविज्ञाताः सन्ति, यत्र क्रियायाः ज्ञातमेव नास्ति, सः अतिपरोक्षवृत्तयः इति। नि उपसर्गपूर्वक गम धातोः त्रिन् प्रत्यय कृते सति अनुबन्धलोपे गकारस्य स्थाने घकारः एवं च तकारस्य स्थाने टकारः नकारस्य स्थाने अनुस्वारः यदा परसवर्णः भवति तदा निघण्टु शब्दस्य सिद्धिः जायते। अत्र शब्दाः त्रिविधाः भवन्ति। निगमयित्री, निगन्तु, निघण्टु इति। पूर्वं निगमयित्री, अपरं निगन्तु, निघण्टु। ज्ञातम्? अग्रे चलामः। तर्हि तत्र मनसि जिज्ञासा भवति कथं गकारस्य स्थाने घकारः, टकारस्य स्थाने तकारः वा तकारस्य स्थाने टकारः इति। तर्हि निरुक्ते पञ्चविधं निरुक्तम् इति भवति।
निरुक्तं कतिविधं तर्हि पंचविधं निरुक्तम् इति उच्यते। किमस्ति वर्णागमो वर्णविपर्ययश्च द्वौ चापरौ वर्णविकारनाशौ धात्वोस्तदर्थातिशयेन योगात् तदुच्यते पंचविधं निरुक्तम्। तत्र एकमस्ति वर्णागमः, वर्णस्य आगमः भवति, अपरः वर्णविपर्ययः, वर्णस्य विपर्ययः भवति, वर्णागमो वर्णविपर्ययश्च वर्णस्य विकारः, वर्णनाशः, धातोः अतिशययोगः, पंचविधं निरुक्तम् इति उच्यते। वर्णागमो वर्णविपर्ययश्च द्वौ चापरौ वर्णविकारनाशौ धातोस्तदर्थातिशयेन योगात् तदुच्यते पंचविधं निरुक्तम् इति पंचविधं निरुक्तम् इति उच्यते। तत्र प्रतियोगिता परीक्षायामपि आगच्छति कतिविधं निरुक्तं, तर्हि पंचविधं निरुक्तम् इति ज्ञातव्यम्। अग्रे पंचविधं निरुक्तं यद्वर्तते तेषां सर्वेषाम् उदाहरण रूपेण पश्यामः तर्हि एकः श्लोकः वर्तते। भवेत् वर्णागमाद् हंसः सिंहो वर्णविपर्ययात् गूढोत्मा वर्णविकृतेः वर्णनाशात् प्रशोदरम्। भवेत् वर्णात् गमो हंसः इत्युक्ते हंसः शब्द वर्तते, तस्मिन् आगमः भवति, कस्य अनुस्वारस्य आगमः भवति। तत्र किमस्ति, मूल शब्दः वा धातु वर्तते हस्, हस् धातुः इति वर्तते, तत्र अनुस्वारस्य आगमः भवति। तदा यदा अनुस्वारस्य आगमः भवति हस् धातोः तर्हि हंस इति रूपं भवति। तत्र सकारस्य ऋत्विसर्ग इत्यादिकं कृत्वा हंसः इति रूपं भवति। तत्र वर्णागमस्य उदाहरणमस्ति हंसः। वर्णविपर्ययः, वर्णविपर्ययः किमस्ति, वर्णविपर्ययः भवति हिंस धातु वर्तते, हिंस धातुः, तर्हि हिंस धातोः स्थाने सिंह इति शब्दस्य निष्पत्तिर्भवति। कुतः, तर्हि हकारस्य स्थाने सकारः भवति, तत्र वर्णविपर्ययः भवति। हकारस्य स्थाने सकारः, सकारस्य स्थाने हकारः, एवं कृत्वा हिंस इति सिंह रूपे परिवर्तितं भवति। तथैव किशता इति शब्दः वर्तते, किशता, कशिता, कशिता इति शब्दस्य सिकता इति रूपं भवति, सिकता, सिकता इति तत्र शीप इति उच्यते, शीप समुद्रे भवति। कशिता इति शब्दस्य सिकता भवति। अत्र वर्णविपर्ययः कीदृशः, तर्हि ककारस्य स्थाने सिकारः, तर्हि कशिता इति सिकता रूपे परिवर्तितं। तथैव सर्जुः शब्दः वर्तते, सर्जुः, सर्जुः इति शब्दस्य रज्जुः इति भवति। अत्रापि विपर्ययः दृश्यते। तत्र वर्णविकारः, वर्णेषु विकारः भवति। यथा गूढात्मा इति शब्दः वर्तते, तस्मिन् यदा विकारः जायते तर्हि गूढोत्मा इति भवति। गूढः आत्मा यस्य सः गूढोत्मा वा गूढात्मा इति। यथा दीननाथः इति मूल शब्दः वर्तते, तस्य वर्णविकारः यदा भवति तर्हि दीनानाथः इति रूपं भवति। वर्णनाशः इत्युक्ते वर्णनाशः कदा भवति, पृषोदरम् इति शब्दः वर्तते। तर्हि अत्र पश्यतु, पृषत् उदरं यस्य सः पृषोदरम्, तर्हि पृषत् उदरं, पृषत् उदरं पृषोदरम्, अत्र तकारस्य लोपः जायते। तकारस्य लोपः यदा भवति तदा पृषोदरम् इति रूपं भवति। अत्र वर्णनाशस्य उदाहरणं पृषोदरम्। तर्हि
वर्णागमस्य उदाहरणं हंसः, वर्णविपर्ययः सिंहः, सिकता, रज्जुः, वर्णविकारः गूढोत्मा, दीनानाथः, वर्णनाशः, प्रचोदनम्। अग्रे पंचम धातोः अतिशययोगः। अत्र धातोः कुत्र कुत्र धातोः अतिशययोगः भवति, यथा अग्निर्मूर्धादिवः इत्यादि मंत्रेषु धातोः योगः दृश्यते। अग्रे चलामः। तर्हि कथयति अपि वा आहनना देवशिः समाहता भवन्ति। अपि वा, अपि च अयं प्रकारः निघण्टु शब्द निर्वचने यदा एवं न भवति तर्हि एवं करोतु। तर्हि कः तर्हि आहनना न तु निगमनादि अत्यभिप्रायः पाठार्थे वर्तमानस्य हन्तेः अनेकार्थत्वात् धातूनां वर्णव्यापत्या हकारस्य स्थाने घकारः तस्य टकारः। ब्राह्मणे इदम् आहतं, सूत्रे इदम् आहतम्। अत्र पाठार्थे हन्तेः प्रयोगः दृश्यते। तत्र ब्राह्मणे इदम् आहत, सूत्रे इदम् आहत, सूत्र में ये आया है, ठीक है। तो अत्र पाठार्थे हन्तेः प्रयोगः अत्र दृश्यते। तर्हि हनयन्ति इति शब्दः समाहनयन्ति मंत्रार्थान् बोधयन्ति इति निघण्टवः इति व्युत्पत्तिः वर्तते। समाहनयन्ति मंत्रार्थान् बोधयन्ति इति निघण्टवः इति। सम तथा आंग उपसर्ग वर्तते। हन् धातोः त्रिच प्रत्यय कृते सति अनुबंध लोपे सम स्थाने नि, सम इति उपसर्गे नि भवति, सम नि। एवं च हकारस्य घकारः, तकारस्य टकारः, नकारस्य स्थाने अनुस्वारस्य परसवर्णं कृत्वा निघण्टुः शब्दस्य निष्पत्तिः ज्ञायते। तर्हि अत्र पश्यतु, एकवारं स्पष्टं भवति। सम इति उपसर्ग वर्तते, उपसर्गद्वयम् अस्ति अत्र, सम आंग। अत्र सम इति उपसर्गस्य उपसर्गे नि भवति, हन् इति घन् भवति, हकारस्य घकारः इत्युक्ते हन् इत्यस्य स्थाने घन्। तर्हि टकारः अस्ति, तर्हि परसवर्णः यदा भवति तर्हि निघण्टुः इति शब्दः भवति। अत्र द्वितीय प्रयोगः। तृतीयं यद्वा समाहृता भवन्ति। अत्र अस्ति यद्वा समाहृता भवन्ति, तर्हि समाहृताः इत्युक्ते समाह्रियन्ति इति तृतीयं। समाह्रियन्ति इति समाहृताः निघण्टवः। अत्र सम आंग उपसर्ग वर्तते। ह्री धातोः तृन् प्रत्ययः वर्तते, ह्री धातुः वर्तते। अत्र तृन् प्रत्यय कृते सति अनुबंध लोपे सम इत्यस्य स्थाने नि एवं च हकारस्य स्थाने घकारः, तस्य टकारस्य स्थाने टकारः निघण्टु शब्दस्य निष्पत्तिर्भवति। यदा टकारस्य स्थाने टकारः भवति, अत्र एकवारं पश्यामः। सम वर्तते, सम इत्यस्य स्थाने नि, हकारस्य घकारः गुणः भवति। तर्हि हकारस्य गुणः घकारः पुनः गुणः भवति, गुणः भवति। तर्हि अत्र ह्री इति वर्तते, ह्री। तर्हि रकारस्य यदा गुण भवति तदा अर् भवति, यदा वृद्धिः जायते तदा आर् भवति। तर्हि अत्र ह्रिकारस्य किं रकारस्य गुणः भवति, तर्हि अर्
इत्यस्य र भवति, र इत्यस्य ण भवति, रसाभ्यां णोनः इति सूत्रेण। तर्हि निघण्टुः इति शब्दस्य निष्पत्तिः भवति अत्र इति तृतीयः। अत्र ध्यातव्यम् अस्ति यत् यद्यपि निघण्टु शब्दः वर्तते, निघण्टु शब्द निष्पादने निगमनम्, आहनम्, समाहरणम् एते तिस्रः क्रियाः भवन्ति। मया पूर्वमेव उक्तमासीत् एकं द्वे त्रीणि। एकम् अस्ति ते निगन्तव एव सन्तो निगमनान् निघण्टव उच्यन्त इत्यौपमन्यवः इति औपमन्युः मतम्। अपि वा समाहता भवन्ति यद्वा समाहृता भवन्ति, अपि वा हननात् देवस्युः, आहननात् अपि तत्र तथैव निगमनान्, आहननात्, समाहरणात् एते तिस्रः क्रियाः भवन्ति। किं कुत्र? निघण्टु शब्द निष्पादने। तथापि पंचाध्यायी, मया पूर्वमेव उक्तं, पंचाध्यायिकः निघण्टु ग्रन्थः पंचाध्यायी। पंचाध्यायी रूप निघण्टु ग्रन्थे ये गवादि शब्दाः पठिताः सन्ति तेषां निरुक्त द्वारा ज्ञानं भवति। भूत्वा वेद मंत्रस्य अर्थस्यैव बोधं कारयति। निरुक्तस्य किं कार्यं? वेद मंत्रस्य यत् अर्थः वर्तते तस्यैव बोधं कारणीयम् इति। तथैव तेषां निरुक्त द्वारा ज्ञानं भूत्वा वेद मंत्रस्य अर्थस्यैव बोधं कारयति। एतद् अतिरिच्य अस्य इत्युक्ते निरुक्त ग्रन्थस्य किमपि प्रयोजनं नास्ति। अत्र निघण्टु शब्दः रूढः अस्ति, तदर्थम् एव उक्तं वार्तिककारेण यावता मेव धातूनां लिंगं रूढिगतं भवेत् अर्थश्चाप्य विधेयस्था तथावद्भिः गुण विग्रहः इति श्लोकः वार्तिककारेण उक्तं वर्तते। तत्र यद् रूढं वर्तते तस्य तस्मिन् विषये एव चिन्तयामः। तर्हि अत्र निघण्टु शब्दः रूढः वर्तते। निघण्टु शब्दस्य निष्पादने तिस्रः क्रियाः भवन्ति। निगमनान्, आहननान्, समाहरणात् इति तिस्रः क्रियाः भवन्ति निघण्टु निष्पादने। अत्र निघण्टु पदनिर्वचनम् अस्माभिः पठितं, तदर्थं भवद्भिः अहं श्रुतः, तदर्थं सर्वेभ्यः धन्यवादाः। नमो नमः, नमस्कारः।